हरे अम्मा सहस्रशी रेखा पुरुषः सहस्रक्ष सहस्रपात स भूमिगुं सर्वदश्रुत्वा यतिष्ठद्दशाङ्गुलम्मा पुरुषये वेदगुं सर्वं यद्भूतं च भव्यं माहुता मृततवशेषानो जदन्नेन तिरोहति एतवरस्य महिमातु जयस्य पुरुषः स जातो अचयारिच्यतपश्चाद्भूमिमदपुरः। मैं सहायक प्रोफेसर डॉक्टर धर्मेंद्र तिवारी, वेद विभाग, जूथालाल संस्कृत महाविद्यालय मझौलिया, पश्चिमी चंपारण। मैं आज वेद विषयक जो कि उपशास्त्री में पढ़ाई जाती है प्रथम पत्र में याज्ञवल्क्य शिक्षा के व्याख्या भाग पर हम विचार विमर्श करने जा रहे हैं। एक पदे नीच पूर्व सायावो जाते सुते अपूर्वोपि परस्तद्वद धान्यम सुप्त्वा स्वरीत्यपि। एक पदे नीच पूर्व सयव जात्य इष्यते तद्वद अपूर्व अपि पर जाते इष्यते धान्यम सुप्त्वा सर इति। उपर्युक्त स्वराणां सोदाहरणानि लक्षणानि यथा एक पदे समान पदे नीच पूर्व नीचः पूर्वोजस्य अनुदातात् पर इति सवयवः जकार वकारान्तर्युक्तः सरितः जात्यः एतन्नामकः इष्यते कथ्यते आचार्यैरिति। तद्वद तेनैव प्रकारेण जकार वकारान्तरसहिते एक पदे इत्यर्थः। अपूर्वः नास्ति पूर्वजस्मात् स अपि पुनः अविद्यमान पूर्वा स्वरित इत्यर्थः। परः अन्यः जात्यः इष्यते यथा जेन प्रकारेण लक्षणेन एव उदाहरणानि वर्णितानि सन्ति धान्यं धान्यमसि इति सवकार नीच पूर्वा स्वरितः। अपूर्वो यथा स्वदं वेक्षु एतान्युदाहरणानि तत्तत् स्थानीयानि सन्ति। एवो आभ्यामुदाताभ्यामकारो निहतस्य अजः स च यत्र प्रलुप्यते लिप्येत तम चाभिनिहितं विदुः। ईवु वर्णौ यदोदात्ता वापद्येते जवौ क्वचित् अनुदाते परे नित्यं विद्याच्छैप्रलक्षणम्। उदाताभ्याम एवो आभ्याम यः नियतः अकारः स च यत्र प्रलुप्येत तं च अनिविहितं विदुः आचार्या इत्युपरिष्टाद्योजनीयम्। उदातौ ईवु वर्णौ यथा अनुदाते परे जवौ आपद्येते तदा नित्यं क्षैप्रस्य लक्षणं विद्यात्। उदाताभ्याम उदातस्य ताभ्याम एवो आभ्याम एताभ्याम उदातत्व गुण विशिष्टाभ्याम एकारो काराभ्याम पर इत्यर्थः। जानेता अनुदातत्व विशिष्टः अकारः भवेदिति शेषः स च तादृशः अकारः यत्र यस्मिन् स्थाने एकारो कारान्यतरस्मिन् प्रलुप्यते पूर्ववद्भावेन विलीयेत् तं च एकारो कारान्यतरमेव अनिभिहितम् एतन्नामकं द्वितीयं स्वरितभेदं विदुः। जानन्ति विद्वांसः उदाहरणानि यथा ते अप्सरसाम् इत्यत्र वकारे यथा वेदः असि वेदोसि इत्यत्र सोपवीरस्य सोपद विसर्गस्य अकारे चेति उत्वे च। उदातौ उदातत्वगुणसहितौ ईवु वर्णौ इकारो कारस्य यदा यस्मिन् काले क्वचित् कुत्रचित् अनुदाते अनुदातत्व विशिष्टे सवर्णे स्वरे परे जवौ क्रमशः यकारं वकारं च आपद्येते प्राप्नुतः तदा तस्मिन् काले नित्यम अनिवार्य रूपेण क्षैप्रस्य तृतीय स्वरित भेदस्य लक्षणं स्वरूपं विद्यात् जानीयात्। ई वर्णस्योदाहरणं यथा त्र्यम्बकं त्र्यम्बकम् उ वर्णस्य यथा द्रु धन अनः धन द्वनः इति। चतुर्थ भेदस्य स्वरितस्य प्रश्लिष्टस्य लक्षणोदाहरणे
इकारो यत्र दृश्येत इकारेणैव संयुतः उदात्तश्चानुदातेन प्रश्लिष्टो भवति स्वरः। उदात्त इकार अनुदातेन इकारेण एव च संयुतः यत्र दृश्येत स्वरः प्रश्लिष्टः भवति। उदात्त उदात्तत्व विशिष्ट इकार ईवर्ण अनुदातेन अनुदातत्व विशिष्टेन इकारेण ईवर्णेन एव निश्चयेन च पुनः संयुता दीर्घिभावेन सहितः यत्र यस्मिन् स्थाने दृश्येत दृष्टिपथं भवेत् तदा तत्समये स्वरः सन्धिनं निष्पन्नः। स्वरितः स्वरः प्रश्लिष्टः एतन्नामकः चतुर्थ स्वरित भेदकः भवति जायते। अत्रोदाहरणं यथा अभि इंधताम् इत्यत्र सवर्णे दीर्घीभूतः सीगुं सवर्णे दीर्घम् इति जायमानः इकारः उदात्तः वानुदात्तः इत्यपोद्यः ईवर्णमुभयतो हरस्मुदात्त पूर्वं मनुदात्त पर गुं स्वरितम् इति। स्वरितः सान इवर्णा उभयो हरस्व प्रश्लिष्टः इति। तथा च उदात्त पूर्वा स्वरितो व्यंजनेन जूतो यदि एष सर्वो बहुस्वारस्तैरो व्यंजन उच्यते अवग्रहात् परोजस्तु स्वरितः स्यादनन्तरः तैरो विरामं तम विद्या दूदातो यद्यवग्रह। यदि व्यंजनेन जुतः स्वरितः उदात्तपूर्वः एषः बहुस्वारः सर्वः तैरो व्यंजन उच्यते जातु स्वरितः अवग्रहात् अनन्तरः परः जः तु स्वरितः स्यात् अवग्रह उदात्तः तम तैरो विरामं विद्यात्। यदि चेत् व्यंजनेन व्यंजनवर्णेन स्पर्शादिवर्णेन कादियो मावसानः अस्पर्शः जुतः सहितः स्वरितः स्वरितत्वगुणविशिष्टो वर्णः उदात्तपूर्वो यस्मात् स उदात्तपूर्वः उदात्तात् परो भवेदित्यर्थः। तथा चोक्तं प्रातिशाख्ये उदात्तादयः परे सप्त एष बहुस्वारः बहवः अनेके स्वराः स्वरिताः यस्मिन् पदसमूहे स बहुस्वरित विशिष्टः सर्वपदसमूहः पदानां समूहः अखिलः तैरो व्यंजनः तीरा निचत्वेनानरहितो व्यज्यते इति तीरो व्यंजनः स एव तैरो व्यंजनः उच्यते कथ्यते वा। तथा च निष्कर्षात्र स्वरितान्वोदातादि शब्द समूहे स्वरितानां निघातेनानन्तर्धानात् तैरो व्यंजनात् अत्र कानिचिदुदाहरणानि यथा ईडेरन्ते हव्ये काम्ये चंद्रे ज्योते अदिति सरस्वती मही विश्रुतिः। ईडेरन्ते हव्ये काम्ये चंद्रे ज्योतेदिति सरस्वती मही विश्रुतिः। जह तु च स्वरिता स्वर अवग्रहात् पंचविधः कृतधृतादि वृत्ति प्रदर्शनाय कृतात् विच्छेदात् अनंतर व्यवधान रहितः। जह तु च स्वरितः स्याद् भवेत् दृश्ये अवग्रह क्षीणस्य वृत्ति पूर्वखण्डस्य वीरात्मकः उदात्त उदात्तत्व विशिष्टा तमो उदात्तावग्रहात् परम स्वरितम तैरो विरामः तीरा तीर्जग विरम्यते उदात्त अनेनेति तीरो विरामः स एव तीरो विरामः तम षष्ठम भेदम विद्यात् जानी आदिति। अत्रोदाहरणं यथा गोपता वीति गो पतौ इत्यत्र द्वितीया वृत्तौ जोग कारोत्तरः ओकारः उदात्तावग्रह तस्मात् परोजः परारोत्तरवर्ती परितो कारः स तैरो विराम संज्ञको भवति। स्वरितस्य सप्तम अष्टम भेदयोः पादवृत्त तथा भव्योर्लक्षणोदाहरणे स्वरे च स्वरिते चैव विवृत्तिर्यत्र दृश्यते पादवृतो भवेत् स्वारः स्वीत्र आदित्यदर्शनम् उदात्ताक्षरयोर्मध्ये भवेनीचस्त्वग्रहः तथा भव्यो भवेत् स्वारस् तनूनप्यत्र निदर्शनम्। च यत्र स्वरिते स्वरे विवृते दृश्यते स्वारः पादवृतो भवेत् यथा
स्वीत्र आदित्य दर्शनम उदाताक्षरयोः मध्ये नीचावग्रह भवेत् स्वारः तथा भाव्यः भवेत् तनूनप्यत्रे निदर्शनम च पुनः यत्र अस्मिन् स्थाने स्वरिते स्वरितत्वगुण विशिष्टे स्वरे अकारादौ स्वरवर्णे विवृति स्वरयोर्मध्ये संध्याभावलक्षणा दृश्यते अवलोक्यते भवति वा। स्वारः स्वरितत्वविशिष्टो वर्णः पादवृतः पदस्यायं विरामो विवृतिलक्षणः पादः तेन सह विवृत्यते विभज्यते इति पादवृतः इति नामकः। स्वरितस्य सप्तमो भेदः भवेत् भुवादिति भवति वा। यथोक्तं नारदीय शिक्षायां स्वरे चेत् स्वरितं यत्र विवृता यत्र संहिता एतद् पादान्तवृतस्य लक्षणं शास्त्रचोदितम्। अत्रोदाहरणं यथा स्वित्र आदित्यानाम् इति ज्ञेयम् उदाताक्षरयोर्मध्ये तु यदि नीचः अनुदातत्वविशिष्टाक्षर नीचैरनुदातः अवग्रह वृत्ति छेदलक्षणो विरामः भवेत् स्यात्। स्वारः स्वरितः तथा भाव्यः तथा भाव्य इव तथा भाव्यं तदस्य स्थिति तथा भाव्यः एतन्नाम कोष्टमो भेदः भवेत् भूयात् भवति वा। उदाता चानुदात गुं स्वरितमिति निहितमुदात स्वरितम् इति तु अनवग्रहे इत्युत्तरेण सूत्रेण परजुदस्थम् उदाहरणचान्त्र तनुनप्यते इति माध्यन्दिनीनां तु तनुनप्यत्र इति तनुनप्त्रे इत्यत्र द्विवृतस्य तनुशब्दस्थस्य अवगृहीतस्य नुकारस्य उदातात् परत्वेन प्राप्तं स्वरित पोद्य उदाते परे निहितमेव। माध्यन्दिनीय विरुद्धत्वात् स्वरितो न तथा भाव्यः व्यंजन व्यवधानेपि संहितायां स्वरित विधिं तदवादस्य यथा। माध्यन्दिनी विरोधी स्यात् तथा भाव्यस्तु जहाँ स्वरः स्वरौ चैवात्र दृश्यते भिन्नो दातानुदातकौ उदातान्निहित स्वारः स्वरितात् परिचयो भवेत् उदातात्वस्वरितात् पूर्वो नान्यमापद्यते स्वरम् तु तथा भाव्यः जहाँ स्वरः स्यात् अत्र भिन्नोदातानुदातकौ एव स्वरौ दृश्येत। उदातात् निहित स्वारः स्वरितात् प्रचयः भवेत् उदातात् स्वरितात् वा पूर्वः अन्यं स्वरं न आपद्यते। तु यदि तथा भाव्यः तथा भाव्यसंज्ञकः ज स्वरितानां मध्ये पठितः स्वरा स्वरिता स्याद् भवेत्। माध्यन्दिनी विरोधी माध्यन्दिनीय शाखा समधीतोदाहरण विरुद्धा स्याद् भवेत्। यतः यस्मात् कारणात् अत्र माध्यन्दिनीय शाखा समधीत प्रकृतोदाहरण स्थले तनु नपत्र इति तनु नपत्र इत्यादौ भिन्नोदातानुदातकौ भिन्नौ पृथक स्थितौ उदातोनुदातश्च जत्रतौ एवेति निश्चयेन स्वरौ स्वरस्य स्वरस्य तौ दृश्येत प्राप्यते। अतो न्यायं स्वरिता माध्यन्दिनां किन्तु कंप एव तथा चोक्तं वर्णरत्न प्रदीप साय शिक्षायां माध्यन्दिनी विरोधी स्यात्। तथा भाव्यस्तु जः स्वरः भिन्नौ जतोऽत्र दृश्येत तावुदाता अनुदातकौ तस्मान् माध्यन्दिनीयानां पदे कंपो विधीयते। उदातात् उदात्तत्वजुताद्वर्णात् परः तेषां व्यञ्जन व्यवहितोऽपि नीता अनुदातः स्वारः स्वरितः भवेत् इति अत्रापि आवृत्त्या युज्यम्। अत्र उभटाचार्यः प्रागुवर्णादक्षराणां मेकीभावः इत्यादीनां स्वराणाम् अक्षराणां मेकीभावस्य पूर्वो विधि इदानीम् अक्षराणां व्यञ्जनव्यवहितानां यः स्वरसंहितायां भवति स उच्यते उदाता चानुदात गुंस्वरितम् इति। यथा स्वाहा इत्थं स्वरित अस्थलं निरूप्य प्रचितं निरूपयति। स्वरितात् स्वरेतत्वविशिष्टादक्षरात् परोनुदातो व्यञ्जनव्यवहितोऽपि प्रचयः उदातमयः भवेत् स्यात्। तथा चोक्तं स्वरितात्
परमोदातमयम यथा गणानां त्वा गणपति गुंहवामहे प्रियाणां त्वा वृद्धि गुंहवामहे निधीनां त्वा निधि गुंहवामहे बसो ममयाहं जानिगरधमात्म जासि गर्भधम्म इति मंत्रस्य अनुदात्तत्व विशिष्टोक्षरः व्यंजन विहितोपि उदातात् ऊंच स्वरातात् स्वरितात् वा पूर्व आदिभूतः तदा अन्यम स्वरितम प्रचयानंतरात्मकम स्वरम स्वरत्वम नहि आपद्यते प्राप्नोति किंतु अनुदात एव भवति अलम इति विस्तरेणात्र। तो मैं याज्ञवल्क्य की शिक्षा के व्याख्या भाग पर विचार विमर्श हम लोगों ने किया। मैं अपनी वाणी को विराम देता हूँ, फिर अगले दिन हम लोग इस विषय पर चर्चा करेंगे। तब तक के लिए मैं अपनी वाणी को विराम देता हूँ। जय हिंद, जय भारत, धन्यवाद।